ओम श्री गुरुभ्यो नमः। अथ विष्णुसूक्तम्। हरिः ओम। अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्या सप्तदामभिः इदं विष्णुर्विचक्रमे त्रेधानि दधे पदम् समोल्लमस्य पांसुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः अतो धर्माणि धारयन् विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे इन्द्रस्य युज्य सखा तद्विष्णोः परमं पदं सदा पश्यन्ति सूरयाः दिवीव चक्षुराततं तद्विप्रासो विपन्यवो जागृवांसः समिन्धते विष्णोर्यत्परमं पदं विष्णोर्नुकं वीर्याणि प्रवोजय्यः पार्थिवानि विममे रजांसि यो अस्कभायदुत्तरं सधस्तं विचक्रमाणस्त्रेधोरो गायः प्रदद्विष्णुस्तव देवीर्येण मृगो न भीमकूचरो गिरिष्ठाः यस्योरुषो त्रिषु विक्रमणेष्वधिक्षियन्ति भुवनानि विश्वा प्रविष्णवे शूषमे तु मन्म गिरीक्षित उरुगायाय वृष्णे य इदं दीर्घं प्रयातं सदस्थमेको विममे त्रिभिरित्पदेभिः यस्य त्रिपूर्णमधुना पदान्यक्षीयमाणा स्वधयामदं ते यवो त्रिधातो पृथिवीमुदद्यामेको दाधारभुवनानि विश्वा तदस्य प्रियमभिपाथो अस्यां नरो यत्र देवयवो मदन्ति उरुक्रमस्य सहि बन्धुरित्था विष्णो पदे परमे मध्व उत्साह तावां वास्तून्युष्मसिगमध्ये यत्र गावो भूरि शृङ्गा अयासाः अत्र हतदुरुगायस्य वृष्णः परमं पदमवभाति भूरि प्रवःपान्तमन्धसो धियायते महेशूराय विष्णवे चार्चता यासानोनि पर्वतानामदाभ्यामहस्तस्थ तुरर्वतेव साधुना त्वेषमित्था समरणं शिमीवतोरिन्द्रा विष्णो सुतपावामुरुष्यति यामर्त्याय प्रतिधीयमानमित्कृशानो रस्तुरसनामोरुष्यधाः तायीं वर्धन्ति मह्यस्य पौंस्यं निमातरा नयति रेदसे भुजे दधाति पुत्रो वरं परं पितुर्नाम तृतीयमधिरोचने दिवः तत्तदिदस्य पौंस्यं गृणीमसेनस्य त्रादुरवृगस्य मेल्हुषाः यपार्थिवानि त्रिभिरिद्विगामभिरुरुक्रमेष्टोरुगायाय जीवसे
द्वे इदस्य क्रमणे स्वर्दृशो भिक्षायमर्त्यो भुरण्यते तृतीयमस्य न गिरा ददर्शति वयश्चन पदयन्त पदत्रिणाः चतुर्भिः साकन्नवतिञ्च नामभिश्चक्रन्न वृत्तं व्यदीं रविविपत बृहच्छरीरो विमिमानऋक्वाभिर्युवा कुमारः प्रत्येत्याहवम् भवामित्रो न सेव्यो घृतासुतिर्विभूतद्युम्न एव यावो सप्रथाः अधा ते विष्णो विदुषाचिदर्ध्यस्तोमो यज्ञश्चराभ्यो हविष्मदा यः पूर्व्याय वेदसे नवीयसे सुमज्जानये विष्णवे ददाशति यो जातमस्य महतो महिब्रवत्से दुश्रवो भिर्युज्यं चिदभ्यासत तमोस्तोतार पूर्व्यं यथा विदर्दस्य गर्भं जनुषा पिबर्तना आस्य जानन्तो नाम चिद्विवक्तन महस्ते विष्णो सुमतिं भजामहे तमस्य राजा वरुणस्तमश्विना क्रतुं सजन्तमारुदस्य वेधसाः दाधारदक्षमुत्तममहर्विदं व्रजञ्च विष्णु सखीवाम् अपोर्नुते आयो विवाय सजधाय दैव्य इन्द्राय विष्णु सुकृते सुकृत्तरः वेधाजिन्वत्रिषदस्थ आर्य मृदस्य भागे यजमानमाभजत तव श्रिये मरुतो मर्जयन्त रुद्रयत्तेजनीमचारु चित्रम् पदं यद्विष्णोरुपमं निधायितेन पाथि गुह्यं नाम गोनाम् संवां कर्मणा समिषाहीनोमीन्द्रा विष्णु अपसस्पारे अस्या जुषेधां यज्ञं द्रवीणं च दत्तमरिष्टैर्न पदिभिः पारयन्ता या विश्वासां जनितारामतीनामिन्द्रा विष्णो कलशा सोमधाना प्रवाङ्गिरशस्यमाना अवन्तु प्रस्तोमासो गीयमानासो अर्कैः इन्द्रा विष्णु मदपदी मदानामा सोमं यादन्द्रवेणो दधाना संवामञ्जन्त्यक्तुभिर्मतीनां संस्तोमासस्यमानास उक्थैः आवामश्वासो अभिमातिशाह इन्द्रा विष्णु सदमादो वहन्तु जुषेधां विश्वाहवनामतीनामुपब्रह्माणि शृणुतं गिरो मे इन्द्रा विष्णु तत्पनयायं वां सोमस्य मद उरुजक्रमाथे अकृणुतमन्तरिक्षं वरीयो प्रथतं जीवसे नो रजांसि इन्द्रा विष्णु हविषा वावृधानाग्राद्वाना नमसारादहव्या घृदासुती द्रवीणं दत्तमस्मे समुद्रस्थः
कलशः सोमधानः इन्द्राविष्णो पिबतं मध्वो अस्य सोमस्य दस्रा जठरं प्रणेधाम् आवामन्धांसि मदिराण्यग्मन्नुपब्रह्माणि शृणुतं हवं मे उभाजिज्ञथुर्नपराजयेथेन परा जिज्ञे कदरश्च नैनोः इन्द्रश्च विष्णो यदपस्पृदेथां त्रेधा सहस्रं विददैरयेथाम् परो मात्रया तन्वा वृथा ननते महित्वमन्वश्नुवन्ति उभे ते विद्मरजसि पृथिव्या विष्णो देवत्वं परमस्य वित्से न ते विष्णो जायमानो न जातो देवमहिम्नः परमन्तमापा उदस्तभ्नानागमृष्वं बृहन्तं दादर्थप्राजीं ककुभं पृथिव्याः इरावती धेनुमतिः भूतं सूय वसिनी मनोषे दशस्या व्यस्तभ्नारोदसी विष्णवेदे दादर्थ पृथिवीमभितो मयूखैः उरुं यज्ञाय चक्रधुर्लोकं जनयन्ता सूर्यमुषासमग्निम् दासस्य चिद्वृषशिप्रस्य माया जग्नधुर्नरा पृतनाज्येषु इन्द्राविष्णो द्रंहिताशम्बरस्य नवपुरो नवतिञ्च स्नधिष्ठम् शतं वर्चिनः सहस्रं च सागं हतो अप्रत्यसूरस्य वीरान् इयं मनीषा बृहति बृहन्तो रुक्रमा तवसा वर्धयन्ति ररेवां स्तोमं विदधेषु विष्णो पिन्वतमिषो वृजनेष्विन्द्रा वषर्ते विष्णवास आकृणोमि तन्मे जुषस्वशिविविष्टहव्यम् वर्धन्तु त्वा सुष्ठुतयो गिरो मे यूयं पादस्वस्तिभिः सदा नः नूमर्तोदयदे स निष्यन्यो विष्णव उरुगायाय दाशत प्रयसत्रा च मनसा यजात एतावन्तं नर्यमाविवासात् त्वं विष्णो सुमतिं विश्वजन्यामप्रयुधामेव यावो मतिन्दाः पर्चो यथा न सुविदस्य पूरेरश्वावद पुरुश्चन्द्रस्य रायः त्रिर्देव पृथिवीमेष एदां विजक्रमे शतर्च सम्महित्वा प्रविष्णुरस्तु तव सस्तवीयान् त्वेषं ह्यस्य स्तवीरस्य नाम विजक्रमे पृथिवीमेष एदां क्षेत्राय विष्णुर्मनुषे दशस्यन् ध्रुवासो अस्य कीरयोजना सौरुक्षितिं सुजनीमाचकारा प्रदत्ते अद्य शिविविष्टनामार्यशंसामि वयुनानि विद्वान् तन्त्वा गृणामि तव समदौ व्याङ्क्षयन्तमस्य रजस परागे किमित्ते विष्णो परिजक्ष्यं भूत्प्रयद्वक्षेषेऽपि विष्टो अस्मि मा वर्पो अस्मदपगूह एतद्यदन्यरूपसमिधे बभूथा
वषर्ते विष्णवास आकृणोमि तन्मे जुषस्वचिबिविष्टहव्यम् वर्धन्तु त्वा सुष्ठुतयो गिरो मे यूयं पादस्वस्तिभिः सदा नः। ॐ इति विष्णुसूक्तम्।